अस्य श्री सदाशिवस्तोत्रमाला मंत्रस्य नारदर्षिः श्री सदाशिवो देवता अनुष्टुप्छन्दः सदाशिवो बीजं गौरी शक्तिः श्री सदाशिवप्रीत्यर्थं जपे विनियोगः ध्यानं शान्तं पद्मासनस्थं शशधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयमप्येकभागे वहन्तं नागं पाशं च घण्टामथ वरदकरं साङ्कुशं वामभागे नानालङ्कारदीप्तं स्फटिकमणिनिभं नौमि सदाशिवाख्यम्। ॐ स्थिरस्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् खचरो गोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वर्षरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दभिः पवित्रञ्च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रसूर्यशनिः केतुर्ग्रहो ग्रहपतिर्वरः अत्रिरत्या नमस्कर्ता मृगबाणार्पणो नखः महातपा घोरतपा आदिनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगियुज्यो महाबीजो महारेता महाबलः सुवर्णरेताः सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलो वीरो बलो गणः गणकर्ता गणपतिर्दिग्वासाः काम एव च मन्त्रवित्परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धन्वी बाणहस्ता कपालवान् अशनीशतघ्निखड्गी पट्टिशी चायुधी महान् सर्वहस्तः स्वरूपश्च तेजस्तेजस्करो निधिः उष्णिशी च सुवक्तश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च शृगालरूपः सिद्धार्थो मण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः त्रिजटी तिरवासश्च रुद्रसेनापतिर्विभुः अहश्चरो नक्तञ्चरस्तिग्ममन्युसुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः कालयोगी महानन्दः सर्वकामश्चतुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभुजो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपाः पाशो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः
अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमद्मस्तथा तेजोपहारी बलः मुदितो जितो वरः गंभीरघोषो गंभीरो गंभीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित् विष्णुः प्रसादितो यज्ञः समुदो वडवामुखः हुताशनः सहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकलावित् ज्योतिषामयनं सिद्धः सर्वविग्रह एव च शिखे मुण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली वेणवी पणवी ताली खली कालकटङ्कटः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विपोचन विमोचनः सुसहृणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महिचारी स्तुतस्तथा सर्वतूर्यनिदादी च सर्वतोऽद्यपरिग्रहः व्यालरूपो गुहावासी गुहो माली तरङ्गवित् त्रिदशस्त्रिकालधृत कर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः सांख्यप्रसादो दूर्वासाः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो तुल्यो यज्ञविभागवित् सर्ववासः सर्वचारी दुर्वासा वासवो मरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रहकर्ता सर्पचिरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सबलो बलरूपधृत् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाश निर्विकरूपश्च निपाति ह्यवशः खगः रौद्ररूपोऽंशुरादित्यो बहुरश्मि सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निराकरोकः संभग्नश्च सहस्रतः पक्षिश्च पक्षरूपश्च आदिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यश्वत्थोऽर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुर्व्ययः महासेनो विशाखश्च पुष्टिर्भागो गवाम्पतिः वज्रस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्तावृत्तकरास्तालो मधुरमधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तञ्च नन्दिर्नन्दकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दवर्धनः भगहारी निहान्ता च कालो ब्रह्मपितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावनः बीजाध्यक्षो बीजकर्ता आध्यात्मनगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः
दम्भो ह्यदम्भो वैदम्भो वैश्यो वैशकरो कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवच्चक्र एव च नितिर्ह्यति नितिशुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादस्वस्वप्नो दर्पणो तत्त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणशङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तथाङ्गुलब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णस्वर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्ठश्च महाहनुः महानासो महाकम्बुर्महाग्रीवश्मशानभाक् महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महायायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटपः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधकः स्नेहसो स्नेहनश्चैव अजितश्च महामुनिः वृक्षकारो वृक्षकेतुर्नलो वायुवाहनः गण्डली मेरुधामा च देवाधिरतिदेव च अथर्वशीर्षः सामास्यः ऋक्साहस्रामिति क्षणः यजुःपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च गम्भीरः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्तपति स्थिरः द्वादशास्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकारः कालपूजितः सगणो गणकारश्च भूतवाहनसारथी भस्मशयो भस्मगोप्ता भस्मभूतस्तरुग्रहणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्री शुक्लसम्पन्नः शुचिर्भूतनिषेवितः अक्रमस्थक्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखास्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः कपिलः कपिशः शुक्लः आयुश्चैव परोपरः गन्धर्वो ह्यतिस्ताक्ष्य सुविज्ञेयशुशार्दः परश्वधायुधो देवो अनुकारी सुबान्धवः तुम्बवीनो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदयो ह्यनिलो नरः बन्धनो बन्धकर्ता च सम्बन्धविमोचनः यज्ञकारी सकामारीर्महादंष्ट्रो महायुधः अबुधा निन्दितः शर्वः शङ्करः शङ्करोधनः अमरेशो महादेवो विश्वदेवसुरारिः अहिर्बुद्ध्यो नीलभाश्च चेकितानो हविस्तथा अजैकपाच्च कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरी धूमकेतुस्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्ट्रा ध्रुवोधरः प्रभावः सर्वगो वायुर्वामासवितार्विः उषङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलोनलः बलवांश्चोपशांश्च पुराणः पुण्यचुञ्चरी कुकर्ता कुरुवासी कुरुभूतो गुणौषधः
सर्वाशयोदर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंशयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वक्षो बकुलश्चन्दनस्पदः सारग्रीवो महाजत्रो रलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थस्पन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्ततुर्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रमदिन्दितः वाहिता सर्वभूतानां नीलयश्च विभुर्भवः अमोघः संययतो ह्यश्वोर्भोजनः प्राणधारणः धतिमान् मतिमान् दक्षः सत्कर्दश्च युगाधिपः गोपालीर्गोपतिर्गोमो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहपालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपसक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणास्तार्णो वातः परधिपतिखेचरः संयोगो वर्धनो वृद्धो अतिवर्धो गुणाधिकः नित्य आत्मा सहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्णवः आषाढश्च सुषाढश्च ध्रुवोऽथो हरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायस्तीर्थदेवो महार्थः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभावतो रत्नांगो महावर्णवनिपानिवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणो धीरोहश्च शिलाधारी महायशाः सेनाकल्पो महाकल्पो योगो योगकरो हरिः युगरूपो महारूपो महानागमनोवधः न्यायनिर्वपणःपादः पण्डितो ह्यचलोपमः बहुमालो महामालः शशिहरसुलोचनः विस्तारो लवणः कोपस्त्रियङ्गः सफलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शर्वः सर्वायुधधरसः निवेदनसुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवानुत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः कलास्थाली ऊर्ध्वसंमहनो महान् छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयक्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुरुक्वणः हर्यक्षः ककुभो वज्री शतजिह्व सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्तन्तः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतघ्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गर्भस्थिर्ब्रह्म तद्ब्रह्मी ब्रह्मा विद्ब्रह्मणो गतिः अनन्तरूपो नैकात्मा तिग्म तेजा स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्महातरङ्गमनोवजः
चन्दने पद्मनालाग्रः शुभ्योत्तरणो नरः कर्णिकारमहासृग्वी नीलमौली पिनाकधृक् उमापतिरुमाकान्तो जाह्नवीरुद्धुर्माधवः वरो वराहो वरदो वरेण्यः समवास्वनः महाप्रसादो दमनः शत्रुः श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृक् सर्वपार्श्वमुखास्त्रक्षो धर्मसाधरणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषो गुरोवृषेश्वरः साध्यर्षिर्वसुधारेदित्यो निवासा सवितामृतः व्यासस्सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतुस्संवत्सरो मासः पक्षसंख्या समापनः कलाकाष्ठा लवामात्रा मुहुर्मुहुः पक्षपक्षणाः विक्ष्वक्षेत्रं महाबीजं लिङ्गमाद्यस्तु निर्गमः सदस्वत्यक्तव्यक्तं पितामाता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं निर्वाणं ह्लानशश्चैव ब्रह्मलोकः परागतिः देवासुरनिर्माता देवासुरपरायणः देवासुरगुरुदेवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगुणाश्रयः देवासुरगणाध्यक्षो देवासुरग्रहाग्रणिः देवदेवो देवर्षिर्देवासुरपरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवतात्मान्तसम्भवः उद्भितत्रिविक्रमो वैद्यो विरजो निरजो मदरः ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोग्रवरसूक्ष्मः सर्वदेवस्तपोमयः संयुक्तः शोभनो वज्री प्रासानं प्रभवो व्ययः गुहः कान्तो निजस्सर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बर्भो राजराजो निरामयः अभिरामः सुवर्णो विरामा सर्वसाधकः लाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थसिद्धभूतार्थो अचिन्त्यः सत्यसवर्तशुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजश्च शिववान् श्रीवर्धनो जगत् शान्तं पद्मासनस्थं शशधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयमप्येकभागे वहन्तं नागं पाशं च घण्टामथ वरदकरं साङ्कुशं वामभागे नानालङ्कारदीप्तं स्फटिकमणिनिभं नौमि सदाशिवाख्यम् इति श्री शिवसहस्रनामस्तोत्रं सम्पूर्णम्।